अभ्यस्तिरोधा जायत अध्यस्तिरोधा जायत अध्यस्तिरोधा जायत तव वैश्रवणः सदा तव वैश्रवणः सदा तव वैश्रवणः सदा तिरोधे हि सपत्नान्नः तिरोधे हि सपत्नान्नः तिरोधे हि सपत्नान्नः ये अपोष्णन्ति केचन ये अपोष्णन्ति केचन ये अपोष्णन्ति केचन वाष्ट्रीं मायां वैश्रवणः वाष्ट्रीं मायां वैश्रवणः वाष्ट्रीं मायां वैश्रवणः रथगुं सहस्रबन्धुरम् रथगुं सहस्रबन्धुरम् रथगुं सहस्रबन्धुरम् पुरुश्चक्रगुं सहस्राश्वम् पुरुश्चक्रगुं सहस्राश्वम् पुरुश्चक्रगुं सहस्राश्वम् आस्थाय याहिनो बलिम् आस्थाय याहिनो बलिम् आस्थाय याहिनो बलिम् यस्मै भूतानि बलिमावहन्ति यस्मै भूतानि बलिमावहन्ति यस्मै भूतानि बलिमावहन्ति धनं गावो हस्ति हिरण्यमश्वान् धनं गावो अस्ति हिरण्यमश्वान् धनं गावो अस्ति हिरण्यमश्वान्